श्री गुरुभ्यो नमः। श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। अस्मिन् सुदिने अभिनव विद्यातीर्थ स्वादि विद्वत्सभायाः अस्य शैक्षिक वर्षस्य इदं चतुर्थं सत्रं विजयदशमी उपलक्षिते दिने अस्माभिः प्रचाल्यते। तत्र च अस्माकं आह्वानम् अंगीकृत्य समागताः प्रोफेसर रामसुब्रह्मण्यन महोदयः अस्माकं सर्वेषामपि सुपरिचिताः। ते आहूताः अस्माभिः बहुकालात् पूर्वमेव आहूताः। तदा तदा कार्यक्रमाः सन्ति इति कृत्वा सभा उत्कृष्टा सञ्जाता। इदानीम् अस्मिन् दिने सुदिने अस्माभिः इदं सत्रं समनुष्ठीयते। कारणान्तरवशेन अस्याः सभायाः प्रातः निर्वाहः चिन्तितः आसीत्, किन्तु यदृच्छया इयं सभा उत्कृष्टव्या पुनः सञ्जाता। तत्रापि तेषाम् अनुमतिः प्रार्थिता, सपद्येव अङ्गीकृतवन्तः मध्याह्ने आगच्छामि इति। अतः तान् वयं सप्रश्रयं स्वागतीकुर्मः। छन्दे अहं किञ्चित् गवेषणं कुर्वन् अस्मि, तदेव अत्र विदुषां पुरतः उपस्थापयामि इति सङ्कल्प्य आगच्छामि इति पुनः प्रागेव विनिवेदितमासीत् तैः। तदनुसारेण सः विषयः निश्चितः। तर्हि सः विषयः अपरिचितः, बहूनां सुपरिचितो भवतु इति दृष्ट्या अस्माभिः सः विषयः अस्माभिः स्थितः। तस्य च ध्वनिमुद्रणमपि कर्तुम् एका व्यवस्था सञ्जाता आसीत्, तदपि अस्माभिः कृता अस्ति। इदानीं सभायाः समारम्भे वैदिकीं प्रार्थनां विधातुं कलाशालीयः छात्रः समाहूयते। एवं दीपप्रज्वालनेन सभायाः शोभाम् अभिवर्धयन्तु इति विशिष्टातिथिवर्याः एवं गुरुचरणाश्च सादरं सम्प्रार्थ्यन्ते। स्वाधिष्ठया मधिष्ठया पवस्वसो मधारया इन्द्राय पादवे सुतः रक्षोः विश्वचर्षणिः अभियो निमयो हते द्रोणे सधस्तमासदते वरिवोधातमो भुवः मंहिष्टो वृत्रहन्तमः परशिराधो मघोनां ये देवेषु निधिमानाहम् ॐ। साधुवादाः समर्प्यन्ते। रांगव प्रदानेन विशिष्टातिथिवर्यान् सम्मानयन्तु इति गुरुचरणाः सम्प्रार्थ्यन्ते। सर्वेषाम् अस्मिन् कार्यक्रमे सङ्गतानां स्वागतं व्याहरामः। अद्य भाग्याद् अस्माकम् आमन्त्रणम् अङ्गीकृत्य इमे आचार्याः समागताः वर्तन्ते। एते के इति यदि भवन्तः न जानन्ति तर्हि भवतामेव दोषः सः इत्येव मन्तव्यमस्ति, न तु एवं वर्तते। यतः एते अस्माकम् अत्यन्तं सर्वत् अनेक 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 अनेकदृष्ट्या अत्यन्तं निकटस्थाः दूरस्थाः अपि तद्विके इति श्रुतेः। अतः एते यद्यपि अस्माभिः अत्र समीपस्थाः सन्तोपि अनेकेषु कार्यक्रमेषु भागं ग्राहयितुं तत्र कश्चित् क्लेशो भवति, तेषां भागग्रहणे ते दूरे
मुंबई देशे कार्यं कुर्वन्ति अपि च जगति तले सर्वत्र तेषां कार्यक्रमाः वर्तन्ते। भारतीय विद्यानां अनेकविधान् प्रचारान् कर्तुं ते सर्वत्र लोकेषु संचरन्तः भवन्ति, सर्वभूत सुहृदः भवन्ति, तेषां चित्तस्य नैर्मल्यं मुखादेव अवगन्तुं शक्यते। तस्मात् बहु नाधिकं वक्तव्यमस्ति। यद्यपि तेषां प्रोफाइल वा इत्यादिकं न पठितं, तत् पठित्वा बहु वक्तुं शक्यं, तथापि इदानीम् अस्मिन् कार्यक्रमे स्वल्पैर्वचोभिः तान् प्रणम्य तेभ्यः स्वागतं समर्प्यते। मम तु तत्र सतीश महोदयाः वदन्ति स्म तेषां कथं विद्याशास्त्राध्ययने प्रवृत्तिर्जाता इत्युक्ते, आदौ एतैः सह सम्बन्धो जातः। गुरुगृहे स्थितिकाले एतैः सह सम्बन्धो जातः। एते च अत्यन्तं प्रीतिं प्रदर्शयन्ति। कस्मिन् विषये प्रीतिः, इयं कस्मात् कारणात् प्रीतिः इत्यपि नावगम्यते, तथापि अत्यन्तं प्रीतिः प्रदर्श्यते। यद्यपि दृढरूपेण अध्ययने मया आलस्यं प्रदर्शितं तथा न प्रवृत्तम् आरम्भे, तथापि सा प्रीतिः तथैव अनुवर्तमाना अस्ति। क्रमेण क्रमेण किं जातम् इत्युक्ते, अस्याः प्रीतेः उचिता योग्यता मया सम्पादनीया, अन्यथा एवं न स्थातुम् उचितम् इति तथा मया प्रवृत्तम् इति ते असकृत् उक्तवन्तः। तस्मात् तत्तु तैर्यदुक्तं तत् सत्यमिति अस्माकं सन्देहो नास्ति, यथा इदानीमपि तथैव भवन्ति। अनेनैव वेषेण सर्वत्र ते सञ्चरन्तः भवन्ति। भारतीयविद्यानां सर्वत्र माहात्म्यस्य घोषणे बद्धश्रद्धाः भवन्ति। तादृशाः महात्मानः अस्माकमपि स्वागतम् उररीकृत्य अत्र समागताः। विशिष्टम् इमं विषयं प्रस्तोतुम् अत्र समुपविष्टाः सन्ति। ते एतादृशानां विषयाणाम् एवं रीत्या आधुनिकपद्धत्यनुसारं प्रस्तावेपि निपुणाः भवन्ति। सामान्य प्राचीनपद्धत्यनुसारं वाक्यार्थनिरूपणेपि निपुणाः भवन्त्येव, यतः क्रमेण वेदम् अधीत्य शास्त्रं वेदान्तशास्त्रं चरणानां निकटे एवम् अस्माकं गुरुवर्याणां निकटे सर्वत्र बहुत्र अधीत्य तेनालीपरीक्षाम् उत्तीर्य एवं शृङ्गेरीश्रीचरणानां पुरस्तादपि बहुवारं वाक्यार्थविचारादिकं प्रस्तुतवन्तस्सन्ति। तत्र तत्र वाक्यार्थसभास्वपि भागं गृह्णन्ति। एतत् सर्वं मया बहु दूरम् अत्र स्थित्वा वक्तुम् अनुचितमित्येव अहं चिन्तयामि। सर्वान् सर्वेपि भवन्तः एतान् आचार्यवर्यान् जानन्ति एव इति नाधिकं वक्तुम् इच्छामि। तेषां समयः न अस्माभिः अपहर्तव्यः इति तेषां वाचम् एव अग्रे शृणुमः इति तदर्थम्। युहन्तः प्रविश्य ममवाच इमां प्रसुप्तां सञ्जीवयत्तिखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं। यं गुरुं हि स्वयं सत्यः प्रज्ञाभक्तिविनीतयः दीप्तिश्चापि व्रता नित्यं तं गुरुं प्रणमाम्यहं। सदाशिवसमारम्भां शङ्कराचार्यमध्यमां
अस्मदाचार्य पर्यन्तं वंदे गुरुपरंपरां। यत्र अहम् इदानीम् उपविष्टः तत्र बाल्ये वयसि रममाणः आसम्। प्रायः अस्मिन्नेव स्थले अस्मत् पितृचरणाः उपषष्टिवत्सरेभ्यः प्राक् अध्ययनं कृतवन्तः। अहं तु षड्वर्ग संवत्सरेभ्यः प्राक् कदाचित् अत्र कक्ष्यासु प्रविष्टोपि। यदा तत्र विवेकानंद कलाशालायां फ्री पीरियड इत्युच्यते भवति तदा अत्र आगत्य कदाचित् व्याकरण कक्ष्यायां उपविष्टः। श्रीवत्साङ्काचार्याः इत्यासन् महता उत्साहेन ते पाठयन्ति। यदा यदा अवसरः लभ्यते तदा तदा आगत्य अहं शृण्वन्नासं। तैः सूचितश्च रात्राव आगत्य यदि अध्येतुं शक्यते तर्हि तत् पाठयितुमपि अहम् उत्सुकः इति। परन्तु कार्यान्तरवशात् तत् नाभवत्। अथापि किञ्चित् श्रुतवान्, बाल्ये वयसि अत्र क्रीडितवांश्च, अत्र क्रिकेट् इत्यादिकम्। इदानीं तादृशं भवनं नासीत्। अस्मिन् विद्यालये भणितुम् अवकाशः लब्धः इति सभायाः आयोजकेभ्यः अन्येभ्यश्च मदीयान् धन्यवादान् समर्पयामि। अत्र च ये समागतास्सन्ति, गुरुवर्याः मणिद्राविडमहाशयाः, अस्मिन् मित्रमणयः, महेश्वरन् इत्यादयः, उमापति इत्यादयः ये वर्तन्ते, तेभ्यः अपि अन्येभ्यः आचार्येभ्यः अपि मदीयान् नमोवाकान् निवेद्य सम्प्रति छन्दश्शास्त्रविषये किञ्चित् प्रस्तोतुम् अभिलषामि। तत्र वेदाङ्गेषु इदम् अन्यतमम् इति। भोः एतत् कथम् अग्रे गच्छति? विच् बटन् टु प्रेस् डौन्? न गच्छति। हेङ्ग्, ओके, नो साइडर। हाँ, पेज डाउन, पेज अप। ओके, वयं सर्वे जानीमः यत् छन्दशास्त्रं कवरेज् वरदा चिन्नत् पण्णुमा तत्र वेदाङ्गेषु अन्यतममिदम् इति वयं जानीमः। तत्र उपनिषत्स्वेव श्रूयते, ऋग्वेदो यजुर्वेदः सामवेदः अथर्ववेदः इतिहासः, शिक्षाकल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषमिति इति। तत्र पठितेषु तत्र अन्यतमम् इदं भवति। अपि च तत्र नारदसनत्कुमारसंवादेऽपि इदं यद्यपि साक्षान्न सूचितम् अथापि भगवत्पादैः सूचितं। तत्र नारदः सनत्कुमारम् उवाच, अधीहि भगवः इति। तदानीं तैः पृष्टं, किमधीत्य समागतः? तदुच्यते चेत् अहम् अग्रे वक्ष्यामि इति सनत्कुमारः अब्रवीत्। तदानीं नारदः वदति,
ऋग्वेदं भगवोध्येमीयजुर्वेदम् इत्येवम् उक्त्वा अन्ते नक्षत्रविद्यां सर्पदेवजनविद्याम् एतद्भगवोध्येमी इति उत्तरम् अब्रवीन् नारदः। तदानीं तत्र साक्षात् यद्यपि छन्दःशास्त्रस्य उल्लेखः नास्ति, तथापि भगवत्पादः वदन्ति गन्धयुक्तिनृत्तगीतवाद्यादि इत्येवं वाद्यशिल्पादि इत्यत्र आदिपदेन एतद् ग्राह्यमिति भाति। कदा इदं रचितं पिङ्गलाचार्यैः इत्यत्र एते अध्ययनं कुर्वन्ति, ते शास्त्रकाराः वदन्ति प्रायः 3rd century BCE इत्युच्यते, तदानीम् एतद् रचितम् इति। अयमेव तत्र मूलप्रवर्तकः इत्यस्माभिः अवगन्तुं शक्यते केदारभट्टैः रचितवृत्तरत्नाकरस्य पद्यात्। तैः एवं लिख्यते, पिङ्गलादिभिराचार्यैः यदुक्तं लौकिकं द्विधा मात्रावर्णविभेदेन छन्दः तदिह कथ्यते इति। तत्र पिङ्गलादिभिराचार्यैः इत्युक्तत्वात् एते एव मूलप्रवर्तकाः सूत्रकाराः इत्यपि अस्माभिः अवगन्तुं शक्यते। इदं शास्त्रं कीदृशं वर्तते इत्युक्तौ, छन्दःशास्त्रमपि अस्माभिः अष्टाध्यायी इति वक्तुं शक्यते, यतोहि अष्टौ अध्यायाः अत्र भवन्ति। अपि च सूत्रगणनायां प्रायः 800 सूत्राणि वर्तन्ते तत्र। अष्टसु अध्यायेषु कथं विभक्तम् इत्यपि मया अत्र सूचितमस्ति। प्रथमे च अध्याये 15 भवन्ति, द्वितीये 16 इत्येवं रूपेण गत्वा अन्ततः अष्टमे च अध्याये 35 भवन्ति। अत्र प्रस्तुतश्च विषयः शास्त्रस्य परिचयः आदौ देयः, तदनु किञ्चित् तत्र प्रतिपादितं यद् गणितं तस्यापि अवबोधः यथा स्यात् तथा प्रतिपादयितुम् इच्छामि। अष्टमे च अध्याये वस्तुतः गणितसम्बन्धविषयाः बहवः प्रतिपाद्यन्ते एतैः आचार्यैः, तदनन्तरं किञ्चित् अहं सूचयामि। कोऽयं छन्दः इत्युक्तौ अस्माभिः एवं वक्तुं शक्यते, मात्राक्षरसङ्ख्यया नियता या वा छन्दः इति अस्माभिः वक्तुं शक्यते। मात्रगणनया वा अक्षरगणनया वा या वाक् नियता भवति। इदानीं सः द्विविधः इति कदाचित् कैश्चिदाचार्यैः उच्यते, त्रिविधः इत्यपि कैश्चिदुच्यते। तत्र तु भेदः सामान्यतः अक्षरेण गणना भवति चेत् एकया रीत्या अक्षरछन्दः इति, मात्रया गणना भवति चेत् मात्राछन्दः इति। मात्राच्छन्दस्वपि अवान्तरभेदः कल्प्यते गणच्छन्दः इति, अनन्तरं मात्राच्छन्दः इति। तत्र गणच्छन्दः इत्यस्य कः अभिप्रायः इति अग्रे अहं सूचयिष्यामि। अस्य च प्रामुख्यं तत्र छान्दोग्यब्राह्मणे एवं वर्तते, यो वा अविदितार्षे यच्छन्दो दैवतब्राह्मणेन याजयति वा अध्यापयति इति अग्रे उक्त्वा, स पापीयान् भवति इति उच्यते। इति तत्र छन्दसः अवगमार्थं प्रयत्नः अवश्यं विधेयः इति इदं वाक्यम् अस्मभ्यं सूचयति। छन्दःशास्त्रस्य व्याख्या काचन वर्तते, हलायुधकृता व्याख्या। तस्य नाम मृतसञ्जीविनी इति तत्र नाम दत्तमस्ति। तेन व्याख्यानेन विना स्पष्टम् अस्माभिः अवबोद्धुं न शक्यते इत्येव भाति इदमपि। शैली अपि या वर्तते सापि अत्यन्तं प्राचीना, यथा पाणिनिना कृतं तथैव इति भाति। अत्र एतैः व्याख्यातृभिः आदौ इमानि पद्यानि रच्यन्ते, नमस्तुङ्गशिरश्चुम्बिचन्द्रचामरचारवे त्रैलोक्यनगरारम्भमूलस्तम्भाय शम्भवे, वेदानां प्रथमाङ्गस्य कवीनां नयनस्य च
पिंगलाचार्यसूत्रस्य मया वृत्तिर्विधास्यते। कुतः एतत् कथयामि इत्युक्तौ कवीनां नयनस्य च इति विशिष्य अस्य मुख्यं स्थानं दत्तमस्ति। कवीनां नयनस्य च इति वदन्ति छन्दशास्त्रं पुरस्कृत्य। अपि च क्षीराब्धेरमृतं यद्वत् धृतं देवैः सदानवैः छन्दोब्धेः पिङ्गळाचार्यैः छन्दोमृतं तथोद्धृतम् इत्यपि तत्र वर्तते। अस्मात् इदम् अस्माभिः ग्राह्यं भवति छन्दोब्धेः इति पदात्। तत्र पूर्वमपि स्यात् तत्र क्लेशः भवति मया अवगम्यते। तत्र वस्तुतः छन्दोमृतं तथोद्धृतम् नहीं तत्र छन्दसि क्लेशः इत्युच्यते अथवा कथं नहीं कथं तत्तु वस्तुतः नास्ति। तत्र तथा नास्ति। अत्र तु अनुष्टुब् अनेके प्रकाराः भवन्ति। अथापि अत्र तु प्रसिद्धं यत् लक्षणं भवति तत्र नास्ति व्यत्यासः। षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमम् इति छन्दोमृतं तथोद्धृतम् भवितुमर्हति। अहं तु इदानीं निश्चप्रचं वक्तुं न शक्नोमि। यत्र तथा इति उच्यते चेत् यथा तथा इति स्फुटम् अत्र भवति। यथा एतैः कृतं तथा इति स्पष्टं भवति। अत्र तु क्षीराब्धेरमृतं यद्वत् यद्वत् शब्देन तत्र अस्माभिः योजयितुं शक्यते तथा इत्यस्य। यद्वत् एतैः कृतं क्षीराब्धेः अमृतम् उद्धृतं तद्वत् इति बोधयितुं। तत्र अब्धेः उद्धृतम् इति अयम् अभिप्रायः तत्र बहुभिः आचार्यैः क्रियते। तत्र आर्यभटोपि एवमेव वदति, एते जानन्ति अत्र ज्योतिषाचार्याः वर्तन्ते सदसज्ञानसमुद्रात् समुद्धृतं देवताप्रसादेन सज्ञानोत्तमरत्नं मया निमग्नं स्वमतिना वा इति सोऽपि कथयति। सदसज्ञानसमुद्रात् समुद्धृतं सज्ञानोत्तमरत्नं समुद्धृतं कथं समुद्धृतं स्वमतिना वा इति कथयति। स्वमतिना वा समुद्धृतं सज्ञानोत्तमरत्नं मया निमग्नं तद्वदेव एतैरचार्यैरुच्यते क्षीराब्धेरमृतं यद्वत् धृतं देवैः सदानवैः छन्दोब्धेः पिङ्गळाचार्यैः छन्दोमृतं तथोद्धृतम् इति। तत्र प्रथमाङ्गः इति तत्र प्राथम्यं तैस्तैः भिन्नभिन्नया रीत्या वक्तुं शक्यते। यथा वा अयमेव सुब्रह्मण्यः सर्वदेवतापेक्षया उत्कृष्टः इति तद्भक्तैरुच्यते, इयम् अम्बिका एव इति अन्यैरुच्यते। तद्वदेव अङ्गेष्वपि एवं भेदः भवितुमर्हति। इदानीं नयनम् इति तत्र व्याकरणस्यापि कदाचित् व्यवहारः भवति। अत्र एतैः तथा व्यवहारः क्रियते। वेदस्य चक्षुः किल शास्त्रमेतत् इति व्याकरणशास्त्रम् अधिकृत्य कश्चन वदति। तदेव बहुभिः आचार्यैः भिन्नभिन्नया रीत्या प्रतिपाद्यते तच्च शास्त्रस्य प्रामुख्यं बोधयितुम् इति भाति। चक्षुः एवं
एवम् एवम् मुखं व्याकरणं स्मृतम् एवं छन्दः पादौ तु वेदस्य इति एवं सत्यं कवीनां वयनम् इति कथने दोषो नास्ति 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 एवं एवम् एवं सत्यं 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 तत्र केचन अंशाः ये गणितसम्बद्धाः वर्तन्ते तान् सूचयितुम् आदौ किञ्चित् निवेदनीयमस्ति कथम् अस्य गणितेन सह सम्बन्धः भवति इति अग्रे स्पष्टीभविष्यति स्पष्टमग्रे तत्र पिङ्गलाचार्यैः आदौ यः अध्यायः रचितः तत्र तु संज्ञा विधीयते गुरोः संज्ञा लघोः संज्ञा इत्येवं रूपेण गणानां संज्ञा एतत् सर्वं विधीयते तत्र मया तु आदावेव उक्तं यद्वाक्यम् अस्माभिः अक्षरसङ्ख्यया वा मात्रासङ्ख्यया वा नियतं क्रियते यद्वाक्यं नियतं क्रियते तत्र तत् छन्दोबद्धम् इति अस्माभिः व्यवहारः क्रियते तत्रापि अवान्तरभेदाः बहवः भवन्ति कति भेदाः वस्तुतः भवितुमर्हन्ति इत्यादि विषयस्य चिन्ता अत्र विधीयते अस्मिन् शास्त्रे इदानीम् अस्माभिः अक्षरद्वयं गृह्यते चेत् तत्र अक्षरद्वये कति भेदाः भवितुमर्हन्ति इत्युक्तौ चत्वारो भेदाः भवितुमर्हन्ति रमा रामः राम सीता गुरु गुरु इत्यत्र उभयं लघुभूतम् अक्षरं भवति सीता इत्यत्र उभयं गुरुभूतं तथा च भेदचतुष्टयं भवति इति अस्माभिः अवगन्तुं पार्यते मात्रामुद्दिश्य यदि पश्यामः तर्हि सीता इत्यत्र मात्राभेदः इति प्रकारान्तरेण अस्माभिः तच्चिन्त्यं भवति तत्र कति भेदाः इत्युक्तौ मात्रागणनया अस्माभिः तत्र गणनीया भवन्ति इदानीं मया मात्राद्वयमेव दीयते इत्युक्तौ कति भेदाः भवन्ति इत्युक्तौ भेदद्वयमेव भवितुमर्हति गुरुः इति वा भवितुमर्हति मात्राद्वयम् अथवा लघुद्वयं वा पुरस्कृत्य मात्राद्वयं भवति खलु मात्रया गणना क्रियते चेत् अक्षरद्वयं दीयते चेत् चत्वारो भेदाः भवन्ति मात्राद्वयं दीयते चेत् रा इति वा भवति शिव इति वा भवति उभयं मात्राद्वयविशिष्टं परन्तु तदपेक्षया भेदः नास्त्येव इत्येवं रूपेण या चिन्ता विधीयते इदानीं पञ्चमात्रा घटितम् इदं पदम् इत्युक्तौ तत्र कियद्भेदाः भवितुमर्हन्ति इति प्रश्नः उदेति पञ्चाक्षरघटितम् इत्युक्तौ तत्र अवान्तरभेदाः कति भवितुमर्हन्ति इति अस्माकं तत्र चिन्ता विधीयते तत्र आरभ्यते गणनाविषये चिन्ता अस्मिन् शास्त्रे तदेव अत्र मया किञ्चित् सूचितमस्ति वस्तुतः गणितविषये सर्वत्र भवति न केवलम् अस्मिन् शास्त्रे तु एवं गुरोः लघोः गणनायां तत्र अवान्तरभेदाः ये भवन्ति तेषां विषये गणनं भवति तत्र एतच्छास्त्रेपि अन्यत्र तत्र वैदिके कर्मण्यपि तत्र यानि अस्माभिः उपयुज्यन्ते तेषां विषयेपि तत्र गणना आदौ क्रियते एव इदानीं पै इति या सङ्ख्या भवति तत् अत्रैव आरभ्यते कुतः एतत् कथयामि इत्युक्तौ छन्दश्शास्त्रेपि गणितमस्ति तद्वदेव तत्र श्रौतकर्मण्यपि गणितमस्ति तत्र वेदाङ्गेषु बहुत्र भवति इत्येतदर्थम् इदं मया सूचितं के के विषयाः अत्र प्रतिपाद्यन्ते इत्युक्तौ अद्यत्वे तत्र एवं भवति बैनरी अरित्मेटिक् इति अस्माभिः उच्यते तत् अत्र वर्तते काम्बिनटोरिक्स् इत्यपि वदन्ति आङ्ग्लभाषायां तत्रापि अनन्तरं मेरुप्रस्तारः इत्युच्यते पास्कल्स् ट्रयाङ्गल् इति नाम्ना व्यवहारः तदपि अत्रैव दृश्यते अपि च फिबोनाचि सीक्वेन्स् इत्यपि कथयन्ति 1 1 प्लस् 1 2 अनन्तरं एवं रूपेण
तत्सर्वम् अग्रे किञ्चित् यदि शक्यते प्रदर्शयामि। तत् एते सर्वे विषयाः अत्र प्रतिपादिताः भवन्ति। तत्र कश्चन कविः आह महावीराचार्यः इति कश्चन आसीत् नवमे शताब्दे। सः कथयति लौकिके वैदिके चापि तथा सामयिकेऽपि यः व्यापारस्तत्र सर्वत्र संख्यानमुपयुज्यते। कामतंत्रे अर्थशास्त्रे गांधर्वे नाटके च सूपशास्त्रे तथा वैद्ये वास्तु विद्यादि वस्तुषु छंदोलंकार काव्येषु तर्कव्याकरणादिषु कलागुणेषु सर्वेषु प्रस्तुतं गणितं परम् बहुभिर्विप्रलापैः किं त्रैलोक्ये सचराचरे यत्किञ्चिद् वस्तु तत्सर्वं गणितेन विना नहि इति अन्ततो गत्वा समापयति। तत्र छन्दशास्त्रे कीदृशं भवति इति अहं किञ्चित् अन्ततो गत्वा अहं प्रतिपादयितुम् इच्छामि। तदर्थमेव इदम् उद्धृतं तावदेव। मया इदानीं तत्र चित्ररूपेण एतत् प्रदर्शितमस्ति। बीट्स् इति मात्राशब्दः अस्माभिः आङ्ग्लभाषायाम् उच्यते। बीट्स् इति एक बीट् इति नाम्ना व्यवहारः। एकमेव दास्यामि चेत् भेदः एक एव, वस्तुतः नास्ति एव, अतः एकम् इति उच्यते। द्वयं भवति चेत् लघुः लघुः गुरुः इति। त्रयं भवति चेत् तत्र लघुत्रयं गुरुः लघुः लघुः गुरुः इति त्रिधा भेदः भवति। चतुष्टयं दास्यामि चेत् मात्रा चतुष्टयं, तत्र पञ्चभेदाः भवन्ति। मात्रा षट्कं मया दीयते चेत् कति भवति, कति भेदाः? अष्टौ भेदाः। फालो सुबनाची सीक्वेन्स्। अत्र पश्यतु, तत्र पूर्वं या संख्या वर्तते तया संख्या तदुत्तरसंख्या योज्यते चेत् तदुत्तरसंख्या लभ्यते इत्येवं रूपेण गच्छति। वस्तुतः तत्र पैनापल् इति पश्यामः तत्रापि एवं भवति। सो इफ् यू स्टार्ट् कौण्टिङ्ग् तथा भवति। तत्र केषुचित् पुष्पेषु एवं भवति। एवं रूपेण प्रकृत्या एव एषा पद्धतिः अवगन्तुं शक्यते। वस्तुतः अत्र छन्दशास्त्रे मात्राविषये एवं भवति इति एतत् सर्वं किञ्चित् आचार्यैः पूर्वम् अत्र सूचितमस्ति। तत्र एवम् अवान्तरभेदाः मात्रां पुरस्कृत्य कति भवितुमर्हन्ति इति अग्रे मया प्रतिपाद्यते। किञ्चित् सूत्रं स्वीकृत्यैव प्रतिपाद्यते। अत्र तु एतद् ज्ञातव्यं भवति, अनेन किं सञ्जायते इत्युक्तौ रचनायां वैचित्र्यं भवति। रचनायां वैचित्र्यं भवति इदानीम् अत्र किञ्चित् अधीयते वा छात्रैः छन्दशास्त्रं? नाधीयते। तत्र भाषान्तरेष्वपि ईदृशं वैचित्र्यम् अस्ति न वा इति पृच्छ्यते चेत् भाषान्तरेपि भवति, परन्तु अत्र यादृशं वैचित्र्यं भवति तादृशं वैचित्र्यं सर्वथा अन्यत्र क्वचिदपि न भवति। भारतीयभाषासु अन्यास्वपि भवति, कन्नडे वा भवतु अथवा केरलाप्रान्ते वा भवतु तमिळ्मध्ये वा भवतु, अत्र बहुत्र भवितुमर्हति आन्ध्रप्रदेशेपि, परन्तु विदेशेषु कदाचित् भेदः बहुधा नैव दृश्यते। यदि भवति तर्हि लाटिन् लाङ्ग्वेज् मध्ये किञ्चित् भवति, तत्र शेक्स्पियर्स् वर्क्स् अत्र ते एकया एव रीत्या कुर्वन्ति। तत्र लघुगुरु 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 इत्येवं रूपेण समानी इति उच्यते, अथवा गुरु लघुगुरु लघुगुरु लघु इत्यादि, तस्यैव पुनः पुनः आवृत्तिः भवति। न तु यथा अस्माभिः मन्दाक्रान्ता वा हरिणी वा सप्तदश इत्यादि विषयेषु बहवः भेदाः यथा अस्माभिः कल्प्यन्ते। न शक्यते इति वक्तुं न पार्यते, परन्तु न भवति इति न शक्यते इत्यपि स्पष्टम् अस्माभिः वक्तुं न शक्यते।
वस्तुतः अत्र यथा अस्माभिः प्रक्रिया कल्पिता वर्तते गुरुः लघुः इति तादृश प्रक्रिया आंग्लभाषायाम् अस्माभिः अवगन्तुं न शक्यते तैः एवमेव उच्यते स्ट्रेस्ड अनस्ट्रेस्ड इति वदन्ति तावदेव तत्र कथनावसरे कुत्र अस्माभिः स्ट्रेस दीयते कुत्र न दीयते इति अतः एव क्लेशः भवति मया अत्र दीयते मया न दीयते इति उच्यते चेत् क्लेशः भवति तत्र सन्धिः समासः इति तत्र एतैः तथा चिन्तना न कृता इत्येव अहं वच्मि इत्येव तत्र कल्पयितुं शक्यते परन्तु तादृशं चिन्तनं न कृतम् इत्येव भाति यथा अस्माभिः तत्र क्रियापदात् नामपदं गृह्यते तथा तत्रापि अस्माभिः चिन्तयितुं शक्यते तथा भवत्येव कैलकुलेट्स इति कैलकुलेटर कंप्यूट्स इति कंप्यूटर इत्येवं रूपेण अस्माभिः कल्पयितुं शक्यते निष्पत्तिः तत्र सन्धिः नास्ति इत्यपि वक्तुं शक्यते वा न वा इति अहं निश्चप्रचं न वदामि तत्र आङ्ग्लभाषायां कश्चन क्लेशः वर्तते महान् क्लेशः वर्तते तद् उच्चारणे क्लेशः अन्यत्र क्लेशः परन्तु फ्रेञ्च् भाषायां लेटिन् भाषायाञ्च एतत् सर्वं तत्र किञ्चित् चिन्तितमस्ति इति तावदेव इदानीम् अहं वक्तुम् अभिलषामि तदुपरि अस्माभिः सर्वथा नास्ति इति वक्तुं न पार्यते परन्तु तथा चिन्ता न विहिता सर्वथा न विहिता अत्र तु वस्तुतः समासेनैव गृह्यते इति नास्ति तद्विनापि अस्माभिः एवं चिन्ता विहिता वर्तते तेन समासेन किं भवति इत्युक्तौ यतिः तत्र भवितुमर्हति न वा इत्यत्रैव क्लेशः अन्यत्र तु तत्र श्रमः नास्त्येव समासेन एतत् सिद्ध्यति इति वक्तुं न पार्यते अत्र एकमेव पद्यम् आदौ किञ्चित् कथयामि एतत् रमणीयमासीत् पद्यं व्याख्यायां क्वचित् दृष्टम् इदानीम् अहम् अक्षरद्वयं पुरस्कृत्य भेदचतुष्टयम् उक्तवान् अक्षरत्रयं भवति चेत् अष्टौ भेदाः भवितुमर्हन्ति 2 to the power 3 इति उच्यते तत्र अक्षरचतुष्टयं गृह्यते चेत् 16 भवन्ति द्वयं भेदचतुष्टयं त्रयं 2 to the power 3 एवं रूपेण अक्षरच्छन्दसि भवति इदानीं कश्चन प्रश्नः एतैः आचार्यैः चिन्तितः वर्तते इदानीं यदि शास्त्रं पश्यामः छन्दश्शास्त्रं स्वीकृत्यैव पिङ्गळाचार्यैः यद् रचितं तदारभ्य अग्रे वृत्तरत्नाकरादिष्वपि तत्र एकाक्षरच्छन्दः इत्यारभ्य तदनन्तरं 26 एतैः क्रियते तदुत्तरं यद्भवति तत्सर्वं दण्डकम् इत्येवं रूपेण एते वदन्ति तत्र एकाक्षरछन्दसि भेदद्वयं भवितुमर्हति लघुर्वा गुरुर्वा इति द्व्यक्षरछन्दसि भेदचतुष्टयं त्र्यक्षरे भेदाष्टकम् इत्येवं रूपेण भवति तत्र आविंशत्यक्षरं कति भेदाः भवन्ति इति कश्चन प्रश्नः एतैः उपस्थापितः तस्य उत्तरञ्च दत्तमस्ति एकेन सूत्रेण द्विर्द्व्यूनं तदन्तानाम् इति तत्सूत्रं द्विर्द्व्यूनं तदन्तानाम् इत्यनेन अस्माभिः किं ग्राह्यम् इत्युक्तौ पूर्वमेव अस्माभिः तत्र मया अत्र मया 2 to the n इति मया स्थापितमस्ति n इत्यस्य 26 इति 26 इति वयं स्वीकुर्मश्चेत् तत्र 26 वाक्ये 26 कति भेदाः भवन्ति इत्युक्तौ मया 2 to the power 26 इति उच्यते तत्र काचन संख्या लभ्यते तावत्पर्यन्तं कियद्भवति इति चिन्तायां तदन्तस्य या संख्या इत्युक्तौ या संख्या मया दत्ता तस्य या संख्या सा द्विः कार्या
तदनन्तरं द्व्यूनं कार्यम् अत एव टू टु दि एन् प्लस् वन् मैनस् टू इति मया उच्यते तत्र यद्वा तद्वा भवितुमर्हति अत्र पश्यतु तत्र एकं पद्यम् इमां संख्यां बोधयितुं कश्चन रचितवान् षड्विंशतिसप्तशतानि चैव तथा सहस्राण्यपि सप्तपङ्क्तिः लक्षाणि दृग्वेदसुसंमितानि कोट्यस्तथा रामनिशाकरैः स्युः इति केयं संख्या अत्र विहिता इत्युक्तौ षड्विंशतिः पश्यतु 26 सप्तशतानि तथा सहस्राण्यपि सप्तपङ्क्तिः सप्तपङ्क्तिः इत्यनेन किं बोद्धव्यं सप्तदश अत्र पङ्क्तिः इति छन्दसः नाम दशसङ्ख्यावाचकशब्दः एवं लक्षाणि कति दृग्वेद इति उच्यते दृक्शब्देन संख्याद्वयं वेदशब्देन च संख्याचतुष्टयम् अतः 42 lakhs 17,000 इति आगतमस्ति कोट्यस्तथा रामनिशाकरैः स्युः रामनिशाकरैः इत्युक्तौ रामशब्दस्य त्रिसङ्ख्यावाचकत्वं निशाकरः चन्द्रः अतः एकसङ्ख्या तथा च 13,42,17,726 इति संख्या लभ्यते तत्र एतावन्तः भेदाः भवितुमर्हन्ति इति तत्र सूचयितुं सामान्यतः एतदेव अद्यत्वे ज्योमेट्रिक् प्रोग्रेशन् इत्युच्यते टु प्लस् टु टु दि टु प्लस् टु टु दि त्री इत्येवं रूपेण तथा च ज्योमेट्रिक् प्रोग्रेशन् इति तस्य संख्या एवं दत्ता वर्तते तत्र किञ्चिदिव वृत्तरत्नाकरात् सम्बोध्य तत्र अत्र च कः भेदः भवति इति सूचयितुम् इदं मया गृहीतमस्ति तत्र मङ्गलपद्यन्त एवं भवति सुखसन्तानसिद्ध्यर्थं गौरीविनायकोपेतं शङ्करं लोकशङ्कर तत्र वेदार् तत्र पश्यतु लक्ष्यलक्षणसंयुतम् इति एकं पदं प्रयुक्तमस्ति लक्ष्यलक्षणसंयुतम् इति तत्र यस्य वृत्तस्य लक्षणं दीयते तेनैव छन्दसा तद्रचितं भवति मन्दाक्रान्तां बुधिरसनगैः मोहनौ तद्गुरु चेत् इत्येवं रूपेण तस्मिन्नेव तस्य लक्षणं वदन्ति परन्तु अस्मिन् शास्त्रे तु तथा न भवति सूत्रात्मकम् इदं भवति तैः प्रकारान्तरेण वृत्तरत्नाकरं नाम बालानां सुखबुद्धये अपि च एते कथयन्ति पिङ्गलादिभिराचार्यैः यदुक्तं लौकिकं द्विधात् मात्रावर्णविभेदेन छन्दस्तदिह कथ्यते अपि च षडध्यायनिबद्धस्य छन्दसोऽस्य परिस्फुटं प्रमाणमपि विज्ञेयं 37,100 इति तावत्सु परिमितं एतद् रचितमस्ति एतैः अयं ग्रन्थः इदानीं छन्दशास्त्रे कथं सूत्राणि भवन्ति इति पश्यन्तु तत्र तु प्रायः तत्र वृत्तेष्वेव सम्यक् रचितमस्ति सर्वं तत्र वृत्तरत्नाकरे अत्र प्रथमाध्याये एवं सूत्राणि भवन्ति धी श्री स्त्रीं वरासाय कागुहार वसुधास सा ते क्वत् कदा सज्ज किं वदभ् न हसन् गृल् गन्ते ध्रादिपरः हे लौसः ग्लौ अष्टौ वसव इति पञ्चदशसूत्रघटितम् इदं भवति तत्र प्रथमे अध्याये सर्वाणि इमानि सूत्राणि यानि प्रवृत्तानि तानि संज्ञाबोधकानि भवन्ति कथम् इत्युक्तौ
तत्र यमाताराजभानसलगम् इति किमपि बहुभिः अधीयते, अधीतं वा श्रुतं वा? सलगा इति सलगम् इति उभयथापि भवति। तत्र एतत् सर्वैः प्रायः उद्ध्रियते, कुतः इदम् आरब्धम् इति प्रश्नस्य एतावता उत्तरं नास्ति। कश्चन विशिष्ट कम्प्यूटर्ज्ञः कश्चन अपृच्छति इमं प्रश्नं बहोः कालात् प्राक्, प्रायः विंशतिवर्षेभ्यः प्राग् वा पञ्चदशवर्षेभ्यः प्राग् वा सः अपृच्छत् अस्मान्, यमाताराजभानसलगम् इति कुत्रत्यमिदं वाक्यम् इति। कुतः इत्युक्तौ अत्र तत्र कॉम्बिनेटोरिक्स् बहु वर्तते, अतः कम्प्यूटर् मध्ये ग्रन्थं रचयितुं मूलतः कुत्र इदम् आरब्धम् इति जिज्ञासया सः अपृच्छत्। परन्तु प्रायः अत्र उद्धृतम् अस्ति इत्येव अस्माभिः उद्धरणं दत्तं, कुतः आगतम् इति परम्परया आगतं स्यात्। परन्तु तत्र अस्माभिः यमाता इत्यनेन यगणः इति अक्षरत्रयं पुरस्कृत्य तथा बोध्यते। एते आचार्याः धी श्री स्त्री इति आदिमं सूत्रं, मगणस्य संज्ञा यवं दीयते, वरासाय इत्युक्तौ यगणस्य बोधः। तत्र तदक्षरं कीदृशम् इति अस्माभिः अवगम्य तत्र गुरुः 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 अयमेव मगणो भवति इति बोद्धव्यम् इति कृत्वा एवम् एते रचितवन्तः। अत्र पश्यतु, न हसन् इति नगणस्य अष्टममिदं सूत्रं, तदनन्तरं ग्रिल् इति एकं सूत्रमस्ति। तेन किं बोध्यते? यथा पूर्वं धी श्री स्त्री इत्यत्र धी श्री स्त्री इति पदत्रय घटितम् इदं पदम् इत्यपि भाति, परन्तु असम्बद्धं यदि स्यात् तर्हि कश्चन क्लेशः भवति, अतः तस्य अर्थः अपि अस्माभिः वर्णयितुं शक्यते, किञ्चित् अग्रे अहं सूचयामि। अत्र तु न हसन् इति उक्त्वा ग्रिल् इति कथयन्ति, अस्मात् इदम् अस्माभिः बोद्धव्यं यत् लघुः कथं भवति इत्युक्तौ ग्र इति, एतदर्थं ग्रिल् इति एते उक्तवन्तः। अनन्तरं गन्ते इति सूत्रमस्ति, तत्र गन्ते इत्यनेन अन्ते विद्यमानः लघुः अपि गुरुः इति बोधयितुं लु इति अध्याहार्यं भवति, गन्ते इत्यनेन अन्ते विद्यमानः लघुः अपि ग ग इत्युक्तौ गुरुः, ग इत्युच्यते चेत् गुरुः, ल इत्युच्यते चेत् लघुः इत्येवं रूपेण एते संज्ञां प्रयच्छन्ति। अनन्तरं ध्रादिपरः इति वर्तते, तत्र ध्रादिपरः इत्यनेन ध्रा इति संयुक्ताक्षरं, तदादि यदा भवति तदा तस्यापि गुरुः इति संज्ञा अस्माभिः ग्राह्या इति कर्तुं ध्रादिपरः इति, पूर्वस्मात् सूत्रात् ग इति लभ्यते। तदनन्तरं हे इत्यस्ति, हे इत्युक्तौ ग इति गुरोः संज्ञा, हे इति यद्भवति तत् हे ग इति अस्माभिः ग्राह्यं, यथा ग्रिल् इत्यनेन लघुः गृह्यते तथा हे इत्यस्मात् गुरोः संज्ञा विधीयते। तदानीम् अग्रे लौ सः इति वदन्ति, सः इत्युक्तौ सः गुरुः, कीदृशः इति विचारे लौ इति लघुद्वयम् एव गुरुः भवति इति बोधयितुं लौ सः इति। अनन्तरं ग्लौ इति गुरोः लघोश्च संज्ञा, ग्लौ इति क्रियते। अष्टौ वसवयति इति अन्तिमं सूत्रं यद्वर्तते तत् इदं बोधयितुं प्रवृत्तम् अस्मिन् शास्त्रे, तत्र संख्यां बोधयितुं तत्र भूतसंख्या अस्माभिः आद्रियते इति बोधयितुम् अष्टौ वसवः इति, तथा च पञ्चदशसूत्राण्यपि अत्र संज्ञाबोधकानि भवन्ति इति प्रथमोऽध्यायः समाप्तः। द्वितीये च अध्याये छन्दः इति एतत् अधिकारसूत्रम् आन्तं गच्छति इति, तदनन्तरं गायत्री दैव्यकम् आसुरी पञ्चदशा इति, अस्य इदानीं भेदम् इदानीम् अहं न विवृणोमि, परन्तु
इदमपि रमणीयमस्ति नूतनतया बहवः विषयाः अत्र अस्माभिः अधीताः कुतः एतद् आरब्धं शास्त्रम् इत्युक्तौ मया एवं चिन्त्यते वाक् या वर्तते स्वतः प्रवृत्ता वाक् तत्र जिज्ञासा उत्पन्ना स्यात् इदानीं तत्र वेदेपि नमस्ते रुद्रमन्यपुतोत ईशवे नमः नमस्ते अस्तु सन्वने बाहुभ्यामुदते नमः इत्युच्यते चेत् तत्र षोडशाक्षराणि भवन्ति अत्रापि षोडशाक्षराणि भवन्ति तथा च तत्र प्रथमं तत्र अनुष्टुप् छन्दसि रचितम् इति स्पष्टं प्रतिपद्यते एवमेव अहं रुद्रेभिर्वसूभिश्चरामि इत्येवं रूपेण तत्र या वाग् वर्तते वैदिकी वाक् तत्र कीदृशः तत्र भेदः अस्माभिः अवगन्तुं शक्यते इति तत्र विचारणायाम् एतत् सर्वं प्रवृत्तम् इति भाति तत्र तत्र वैदिकवाचः विवेचने आरब्धमिदं शास्त्रम् इति स्पष्टं भाति तदर्थमेव एतत् किञ्चित् अत्र सूचितं भवतु इदानीं कुत्र एषा संज्ञा या विहिता कुत्र उपयुज्यते इति प्रदर्शयितुं तत्र सूत्रद्वयं मया अत्र उद्धृतमस्ति अत्र पश्यतु विद्युन्माला मौगौ इति वदन्ति विद्युन्माला इति अनुष्टुप् छन्दसि अवान्तरभेदः कश्चन तत्र कथं भवति इत्युक्तौ सर्वे गुरवः यदा भवन्ति तदानीं विद्युन्माला इत्युच्यते तत्र छन्दश्शास्त्रे वृत्तरत्नाकरे इति मन्ये मोमो गोगो विद्युन्माला इति वदन्ति मोमो गोगो विद्युन्माला मगणः मगणः गुरुः गुरुः एवं विद्युन्माला भवति इति तेनैव वृत्तेन रचितमस्ति एतैः विद्युन्माला मौगौ इति उच्यते अनन्तरं भुजङ्गप्रयातं यः इति अन्यत्र सूत्रं यः इत्युक्तौ केवलं यगणघटितः सो यगणचतुष्टयं यत्र भवति तत्र यः इति कथनेन कथम् अवगम्यते इत्युक्तौ एका प्रक्रिया एतैः आदृता वर्तते तस्यां प्रक्रियायां द्वादश अक्षराणि यदा भवन्ति तदैव अस्य प्रसारः भवति इति कृत्वा तत्र यगणचतुष्टयेन इदं भुजङ्गप्रयातं निर्वृत्तम् इति अवगन्तुं शक्यते एवं रूपेण एते कथयन्ति अनन्तरं मया व्याख्यायां किञ्चित् कुतः एतैः एवं कल्पना कृता धी श्री स्त्री इति कुतः एतैः कृता तत्र अत्र कश्चन अर्थो भवितुमर्हति न वा इति चिन्तयितुं किञ्चित् अवलोकितम् एतैः एकया रीत्या प्रदर्शितं तदनन्तरं मया प्रकारान्तरेणापि चिन्तितमस्ति अहम् इदानीं वदामि धीश्रीस्त्रीमिति मगणस्य खलु संज्ञा गुरुः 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 यत्र भवति तत्र एते आचार्याः कथयन्ति तत्र किञ्चित् तत्र स्वारस्यम् उत्पादयितुं यस्य धीः तस्य श्रीः बुद्धिपूर्वकत्वाद् विभूतेः इति कथयन्ति तदनन्तरं यस्य श्रीः तस्य स्त्री यस्य अर्थपूर्वकत्वाद् गार्हस्थ्यस्य इति एते कथयन्ति तदनन्तरं वरासा इति अग्रे वर्तते वरासा इत्यनेन सर्वेषां स्त्रीसाधनोपायानां बुद्धेरुपायस्य माहात्म्यं दर्शयति इति एतैः व्याख्या कृता तत्र च एकं पद्यमस्ति एवम् अर्धाङ्गुलपरीणाः जिह्वाग्रायासभीरवः सर्वाङ्गीणपरिक्लेशम् अबुधाः कर्म कुर्वते इति वदन्ति अर्धाङ्गुलपरीणाः जिह्वाग्रायासभीरवः सर्वाङ्गीणपरिक्लेशम् अबुधाः कर्म कुर्वते तत्र पुरातनकाले तावत् केवलं वाचा एव तत्र पुनः पुनः आवृत्तिः कार्या आसीत् अतः तत्र जिह्वाग्रायासभीरवः ये भवन्ति ते आजन्मकष्टम् अनुभवन्ति इति बोधयितुं तत्र युष्माभिः प्रयत्नः कर्तव्यः इति तत्र मया तु एवं चिन्तितं किञ्चिदिव एतैः प्रदर्शितमस्ति एवं मया प्रकारान्तरेण चिन्तितं तत्र एतेषां सूत्राणाम् अभिप्रायः धीश्रीस्त्री इति यदि वयं बहुव्रीहिसमासं कुर्मः
धीहि एव श्रीः यस्या सा इति कल्पितुं शक्यते खलु धीहि एव श्रीः इति या मनुते सा स्त्री धी श्री स्त्री सा वरा इत्युक्तौ इतरस्त् इतरासाम् अपेक्षया सा वरा इत्युक्तौ इतरे तावत् धनप्रधानाः भवन्ति यथा धीप्रधाना भवति इति कृत्वा वरासा इति तृतीयं सूत्रम् एवं भवति का गुहा इति गुहा इत्युक्तौ वासस्थानम् इति स्वीकुर्मः एते अयं कश्चन पृच्छति तादृशस्त्री कुत्र लभ्यते कुत्र वसति का गुहा इति अस्माभिः प्रष्टुं शक्यते तदानीं गुरुः वदेत् वसुधा अत्रैव उपलभ्यते न तु अन्यत्र इति सः उत्तरं ब्रूयात् इति स्वीकुर्मः अनन्तरम् अयं प्रष्टुं शक्नोति मम का सा लभ्यते वा इति चिन्तयामः तदानीं गुरुः आह सा ते क्व कथं तव लभ्य सा ते क्व लभ्यते त्वं तु मूढः इति सा ते क्व इति अस्माभिः कल्पयितुं शक्यते नहि नहि अहं मूढः न भवामि अहम् अध्येमि इति अहम् अयं छात्रः उत्साहेन वदति अध्ययने कृते कदा सा लभ्य कदा सः इति अस्माभिः वक्तव्यं भवति कदा सः कालः भविष्यति यदा मया लब्धुं शक्यते इति अस्माभिः कल्पयितुं शक्यते तदनन्तरं सः गुरुः तूष्णीमेव आस इति स्वीकुर्मः किं वद इति गुरोसविधे पुनः प्रश्नः किं वद इति सः हसति गुरुः इदानीं न हस इति गुरोः वाक्यम् इत्यपि अस्माभिः स्वीकर्तुं शक्यते यावता त्वं न हसति परन्तु अध्येति तावता न लभ्यते अतः मा हस इति अस्यापि भवितुमर्हति तस्यापि भवितुमर्हति इत्येवं रूपेण अस्माभिः चिन्तयितुं शक्यते इति कमपि मनसि निधायैव एतैः आचार्यैः ईदृशसूत्ररचना कृता इति भाति इति अस्माभिः अवगन्तुं पारि हा आगच्छति आगच्छति तत्र एकाक्षरघटितं छन्दः द्व्यक्षरघटितं छन्दः त्र्यक्षरघटितं छन्दः इति एकाक्षरादारभ्य मा प्रमा प्रतिमा इति तेषाम् उल्लेखः कृतः एवमारभ्य तत्र अत एव वैदिकच्छन्दः कश्चन भवति लौकिकच्छन्दः अपरो भवति वैदिके छन्दसि अस्माभिः तत्र गुरुलघु इति यो भेदः अस्माभिः कल्प्यते तस्य गणना न भवति केवलम् अक्षरमात्रस्य गणना भवति तत्र गुरुर्वा लघुर्वा इति अवान्तरभेदाः ये अस्माभिः अत्र चिन्त्यन्ते ते तत्र न अस्माभिः गण्यते केवलम् अक्षरम् अक्षरमात्रगणनया भवति तत्रापि बहवः भेदाः भवन्ति द्वितीये च अध्याये सम्पूर्णतः तदेव एतैः विचारितम् अस्ति तत्र इदानीम् अहं न प्रविशामि विशिष्य आर्याविषये किञ्चित् अहं सूचयितुम् उद्युक्तः आसम् तत्र पश्यतु अनेन सूत्रेण कश्चन सन्देहः उत्पत्तुमर्हति गन्ते इत्युक्तम् अन्ते विद्यमानः लघुः गुरुः एव ग्राह्यः इति भवता उच्यते चेत् तर्हि तत्र भेदाः ये अस्माभिः कल्प्यन्ते तर्हि भेदेषु अर्थ एव भेदः भवितुमर्हति इति प्रश्नः उदीयात् तदर्थम् एते कथयन्ति एते एव प्रश्नं कुर्वन्ति ग्लितिसमानी इति एकं सूत्रमस्ति समानी इति
छन्दसः नाम अष्टाक्षरघटितं यद् भवति तत्र गकार लकाराभ्यां एव यत् सम्पन्नम् अस्ति तस्य समानी इति नाम ग्लिति समानी इति सूत्रं तत्र उदाहरणमस्ति पश्यतु वसवोऽपि विक्रमेण वासवोऽपि विक्रमेण यत्समानतां नयाति इत्येवं रूपेण गुरुः लघुः इत्येवं तत्र अन्ततो गत्वा तत्र लघुना एव तत्र समाप्तिः भवति नो चेत् भेदः अस्माभिः वक्तुं न शक्यते अतः ग्लितिसमानी इति सूत्रेण गन्ते इति सूत्रस्य विरोधः भवति इति आशंका स्यात् एवमेव तत्र गितिप्रमाणी इति अन्यत् सूत्रं प्रथमतः लघुना आरभ्यते तदनन्तरं गुरुः लघुः गुरुः लघु गुरुः इत्यत्र यत्र भवति तदा एवं ग्लितिप्रमाणी इति अन्यदपि एकं सूत्रमस्ति तत्र अस्य गीत्यार्या इति नाम गीत्यार्या गीत्यार्या इत्यस्य एतदेव उदाहरणं सर्वं लघु तत्र पश्यतु षोडश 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 रमणीयमस्ति एतत् पद्यमपि मदकलखगकुलकलरवमुखरिणी विकसितसरसिजपरिमलसुरभिणी गिरिवर परिसर सरसि महति खलु रतिरतिशयमिह मम हृदि विलसति सर्वं लघु सर्वं लघु सो प्रतिपादं तत्र षोडशाक्षराणि सर्वं लघु पुरस्कृत्य एवं रचितमस्ति रमणीयमपि अस्ति इदानीं ग्लितिसमानी इत्यादीनां पदान्ते वर्तमानस्य ह्रस्वस्य गुरुत्वं न दृश्यते नैष दोषः गन्ते इति सूत्रं पुरस्कृत्य प्रश्नं पृच्छति सर्वत्र पदान्ते वर्तमानस्य ह्रस्वस्य गुरुत्वम् उत्सर्गसिद्धं तच्च लकारश्रुत्यापवादेन बाध्यते ग्लितिसमानी गीत्यार्यालः सि गीत्यार्या मया किमुक्तं गीत्यार्या इत्येव खलु उक्तं खलु हा गीत्यार्या इत्येव हा तस्यैव एतत् उदाहरणं गीत्यार्यालः इत्यादौ सामान्येन विशेषस्य बाधः कस्य न सम्मतः तस्मात् कुचोद्यमेतत् इति तस्य उत्तरं प्रयच्छन्ति इदानीम् आर्यावृत्तं प्रविशामि मात्राच्छन्दसु तत्र आर्या इति सुप्रसिद्धा वर्तते तस्य लक्षणम् एवं स्वरा अर्धञ्च आर्यार्धम् इति कथम् अवगन्तव्यम् अस्य अर्थः स्वरशब्देन सप्तसङ्ख्या ग्राह्या स्वरा अर्धञ्च इत्युक्तौ तत्र सार्धसप्तघटितम् इदं भवति इत्यर्थः किं भवति आर्यार्धम् आर्यावृत्तस्य अर्धं स्वरार्धम् इत्येवं स्वरा अर्धञ्च आर्यार्धं भवति इति तत्र सप्त किं भवति इत्युक्तौ सप्तगणाः इत्युच्यन्ते अत एव गणसङ्ख्यया इदम् अस्माभिः बोध्यम् इति कृत्वा गणच्छन्दः इति व्यवहारः केवलं मात्रया अस्माभिः इदम् अवगन्तुं न शक्यते तत्रापि अवान्तरभेदाः भवन्ति एतादृशगणैर्भाव्यम् इति बहवो नियमाः तत्र वर्तन्ते आर्याच्छन्दसि इति कृत्वा एवं लक्षणं तत्र दत्तमस्ति स्वरा अर्धञ्च आर्यार्धम् इति अत्र एतत् पद्यं पश्यतु द्विपादन्यस्मादपि मध्यादपि जलनिधेर्दिशोऽप्यन्तात् आनीय झटिति घटयति विधिरभिमुतम विधिरभिमतमभिमुखीभूतः द्वीपादन्यस्मादपि विधिः किं करोति इति बोधयितुं रमणीयमिदम् उदाहरणं द्वीपादन्यस्मादपि मध्यादपि जलनिधेः दिशोऽप्यन्तात् आनीय झटिति घटयति रामायणेऽपि द्रष्टुं शक्यते खलु
कीदृशी प्रीतिः आसीत् कैकेय्याः रामविषये? झटिति विधिः घटयति आनीय झटिति घटयति विधिरभिमुखीभूतः। इदानीम् अत्र एतद्ध्येयं पश्यतु, तत्र सप्तगणाः पूर्वार्धे उत्तरार्धे च भवन्ति। एकः गणः मात्राचतुष्टये घटितः तथा च अष्टविंशतिः भवति, तदनन्तरम् अर्धम् इत्युक्तौ द्वयं, तथा च त्रिंशन्मात्रा घटितं भवति पूर्वार्धम्। उत्तरार्धञ्च पुनः मात्रा सप्तकघटितं, परन्तु तत्र षष्ठे, पश्यतु षष्ठे एकः एव लघुः भवति। मू इति तत्र तत्र एवम् अस्माभिः गणसंख्या ग्राह्या भवति आर्यायाम्। अत्र इतोपि नियमाः भवन्ति, तत्र गणेषु कियान् भेदः भवितुमर्हति? इदानीं मात्राचतुष्टयघटितं यत् यः मात्राचतुष्टयघटितः शब्दराशिः एको गणः इत्युच्यते चेत् तत्र कति भेदाः भवन्ति? मात्राचतुष्टयघटितशब्दराशिः एको गणः षट्, षट् भवति वा? मात्राचतुष्टयमेव। इदानीं पश्यतु, मात्राचतुष्टयम् अहं वदामि, विलसति, विलसति इत्यत्र कति मात्रा? चतुष्टयं। सीता इत्यत्र चतुष्टयं, मध्ये तत्र गुरुद्वयम् एकं भवति, लघुचतुष्टयघटितम् एकं भवति, मध्ये किं किं भवितुमर्हति? एकः गुरुः लघुद्वयञ्च भवितुमर्हति खलु, एकः गुरुः लघुद्वयञ्च भवितुमर्हति। तत्र गुरुः आदौ भवितुमर्हति, गुरुः मध्ये भवितुमर्हति, गुरुः अन्ते भवितुमर्हति, तथा च कति भेदाः भवन्ति? पञ्चभेदाः भवन्ति, पञ्चभेदाः भवन्ति। वस्तुतः एकं सूत्रमपि एतैः रचितमस्ति, गौः गन्तमध्यादिर्लश्च इति एकं सूत्रमस्ति। गौ गौ गन्तमध्यादिर्लश्च इति गौ इत्यनेन गुरुद्वयं, गन्तमध्यादिः गन्तमध्यादिः, अनन्तरं लघुद्वयं लघुचतुष्टयं बोधयितुं ल इति, नगणः लघुश्च ल्लश्च इति एकं सूत्रं, तथा च मात्राचतुष्टयघणि घटितगणस्य पञ्चभेदाः भवितुमर्हन्ति। एतत् मनसि स्थापनीयम्। आर्यागतभेदाः कति भवन्ति इति प्रश्ने कृते महती गजनसंख्या लभ्यते। तत्र पश्यतु, द्वीपादन्यस्मादपि, तत्र प्रथमो गणः गुरुद्वयघटितः, द्वितीयश्च तथा, तृतीयः एवं, चतुर्थः एवम् इति अत्र भेदः अस्माभिः दर्शितः। पश्यतु, तत्र षष्ठः अत्र द्वितीय अर्धे षष्ठो गणः लघुः भवति, तत्र प्रथमे च अर्धे तत्र षष्ठः गणः जगणः भवति, लघुः गुरुः लघुः सः जगणः, मध्यगुरुः यः भवति सः जगणः। अयमपि नियमः वर्तते, षष्ठो ज् इति एकं सूत्रमस्ति, षष्ठो ज् इत्युक्तौ षष्ठः गणः गुरुः भवेत् इति बोधयितुम् एकं सूत्रम् अस्ति। द्वितीयार्धे च तत्र अग्रे एतद् प्रथमं सूत्रं, सामान्यतः स्वरा अर्धञ्च आर्यार्धम् इति आर्यायाः स्वरूपं वर्णयन्ति अनेन सूत्रेण। तत्र अग्रे ये नियम, तत्र अयुङ्नज् इति, अयुङ्नज् इत्यनेन किम् अस्माभिः ग्राह्यं? प्रथमो यः गणः, तृतीयः, पञ्चमश्च अथ सप्तमश्च, ज् न भवेत् इत्यर्थः। अयुक् नज् इति निषेधः कृतः। गणेषु, सप्तगणेषु अयुक् न ज् जगणो न भवेत् इति। अनन्तरं षष्ठो ज् इति नियमः।
षष्ठः ज् भवेत् इति। अत्र यदि पश्यामः उदाहरणे तत्र षष्ठः ज् भवति, तत्र षष्ठः अत्र द्वितीये पादे द्वितीयार्धे पश्यतु एवं तत्र तैः कल्पितमस्ति, तत्र एवं विपरीततया एतैः स्थापनीयमासीत्, तद्भवतु। अनन्तरं लौवा इति अग्रिमं सूत्रम्, अनेन किं बोध्यते? लौवा षष्ठो ज् इत्युक्तं षष्ठः लौवा भवितुमर्हति, तथा च आभ्यां नियमाभ्याम् एतदस्माभिः ग्राह्यं षष्ठे गणे भेदद्वयमेव भवितुमर्हति, यदि वा जगणः स्यात् अथवा लौवा स्यात् तस्य स्वरूपम्। अपि च तत्र अयुङ् नज् इति दत्तमस्ति खलु, अयुङ् नज् इत्यनेन तत्र अन्योपि नियमः एतैः कल्पितः वर्तते, तथा च प्रथमः यः गणः भवेत् सः वस्तुतः भेदचतुष्टयघटितः एव स्यात्, द्वितीयश्च यः स्यात् सः भेदपञ्चकघटितः भवितुमर्हति, तथा च प्रथमे तृतीये पञ्चमे षष्ठे च कश्चन नियमः आगतः। तत्र एवं रूपेण एतैः तत्र सूत्रेण नियमाः कल्पिताः वर्तन्ते आर्यावृत्ते एव। अनन्तरं पश्यतु लौ चेत् पदं द्वितीयादि इति एकं सूत्रम्। अत्र लौ चेद् इत्युक्तौ यदि षष्ठः गणः लौ इति एवं रूपेण स्यात् तर्हि अयमपि नियमः परिपालनीयः भवति, कोऽयं नियमः इत्युक्तौ द्वितीयादि इति वर्तते। तत्र उपरि पश्यतु, उपरि लौ इति वर्तते खलु, तत्र लौ मि सपदि इति वर्तते, तत्र द्वितीयादि इत्युक्तौ तत्र गणगत अक्षरेषु द्वितीयाक्षरेणैव पदस्य आदिः स्यात् इति अभिप्रायः। तत्र द्वितीयादिः इत्यनेन यदि षष्ठः लौ इत्येवं रूपेण स्यात् तर्हि द्वितीयाक्षरादेव पदारम्भः स्यात् इति नियमः, ज्ञातं वा? तत्र उदाहरणे मि सपदि इति वर्तते, तत्र सपदि इत्यस्मिन्नेव पदारम्भः भवति इति कृत्वा तादृशः कश्च नियमः तदपेक्षया अधिकः स्थापितः। यदि सप्तमः सप्तमः प्रथमादि इत्युक्तौ यदि सप्तमः लौरूपः स्यात्, सप्तमो गणः यदि लौरूपः स्यात् तर्हि तत्र प्रथमादिः इत्युक्तौ प्रथमाक्षरादेव पदारम्भः स्यात्। तत्र च उदाहरणम् अत्र पश्यतु नुतचतुरा इति, ज्ञाते वा? अतः अयमपि कश्चन नियमः एतैः कल्पितः वर्तते। मया तु पूर्वं चिन्तितं मार्यायां केवलं तत्र मात्रागणनमेव स्यात् इति, तदपेक्षया वस्तुतः बहवः नियमाः एतैराचार्यैः तत्र कल्पिताः वर्तन्ते कीदृशः अयङ्गणः स्यात् इति बोधयितुम्। अपि च तत्र आर्यायाम् एवमपि भेदाः भवितुमर्हन्ति, तत्र पथ्या आर्या, विपुला आर्या, चपला आर्या इत्येवं रूपेण अवान्तरभेदाः कल्प्यन्ते। पथ्या इति कदा व्यवह्रियते इत्युक्तौ तत्र इदं सूत्रं प्रवर्तते, त्रिषु गणेषु पादः पथ्या आद्ये च इति वर्तते। त्रिषु गणेषु पादः इत्युक्तौ तत्र गणत्रयानन्तरं यदि विच्छेदः स्यात् प्रथमार्धे द्वितीयार्धे च, अत एव आद्ये च इति वदन्ति, अन्त्ये च इति अभिप्रायः चकारेण, तथा च आद्ये अन्त्ये च यदि गणत्रयानन्तरं यतिः स्यात् विच्छेदः वस्तुतः स्यात्, विच्छेदः एव स्यात्, तदा पथ्या इति नाम्ना तस्याः आर्यायाः व्यवहारः, पथ्या इति, पथ्या आर्या इति वक्तव्यम्। तदनन्तरं विपुला इति काचन वर्तते, तत्र प्रायः अत्र उदाहरणं चपलायाः वर्तते वा,
विपुला अन्या इति वर्तते। विपुला अन्या इत्यनेन अत्र पश्यतु उदाहरणे स्निग्धच्छाया लावण्येपि इत्यत्र गणत्रयानन्तरं विच्छेदः न भवति लावण्यम् इति पदम्, अतः तत्र भेदः न भवितुम् अर्हति इति कृत्वा तत्र यदि भेदः न स्यात् तर्हि विपुला इति व्यवहारः, यदि भेदः स्यात् तर्हि चपला पथ्या, यदि न स्यात् तर्हि विपुला इति। तत्र प्रथमार्धे विपुला भवितुम् अर्हति, द्वितीयार्धे विपुला भवितुम् अर्हति, तत्र उभयथापि भवितुम् अर्हति। तर्हि कीदृशः भेदः जातः? विपुलायाः पथ्यायाश्च सम्बन्धः एव न स्यात्, विपुला एकरीत्या एव भवितुम् अर्हति, पथ्या एकरीत्या एव भवितुम् अर्हति, विपुला तु त्रिधा भवितुम् अर्हति, विपुला त्रिधा भवितुम् अर्हति। इदानीं तत्र चपला इति काचन वर्तते, तत्र चपलायां तावत् द्वितीयचतुर्थौ गुमध्ये जौ इति सूत्रम्। द्वितीयचतुर्थौ गुमध्ये जौ इति तत्र सूत्रं, तत्र एतैः व्याख्यानावसरे कश्चन तत्र क्लेशः कृतः अस्ति, तत्र अयमभिप्रायः अत्र अधः पश्यतु। तत्र चपलायां द्वितीयचतुर्थौ जौ इति गुमौ इति इदानीं परित्यजामः, द्वितीयचतुर्थौ जौ तथा च कः नियमः क्रियते? षष्ठो जि इति नियमः तिष्ठत्येव। इदानीं द्वितीयचतुर्थौ अत्र उदाहरणे अथः दृश्यते, द्वितीयश्च चतुर्थः षष्ठस्य जकारः भवति, जगणो भवति, सा च द्वितीयचतुर्थौ अपि यदि जौ भवतः, द्वितीयचतुर्थौ यदि जौ भवतः अपि च कश्चन नियमः वर्तते ग्मध्ये इति। ग्मध्ये इत्यनेन तत्र तत्र जगणः यः वर्तते सः गुरुणा उपदष्टः स्यात्, उपदंशः गुरुणा कार्यः इति अभिप्रायः। यदि उपदंशः गुरुणा क्रियेत तर्हि तृतीयस्य एका एव गतिः वर्तते, गुरुद्वयमेव। एवं रूपेण एतैः तत्र एवं सूत्रं प्रवर्तते। तत्र पश्यतु मुखचपला जघनचपला इति द्विधा भवितुमर्हति। पुनः मुखचपला इत्युक्तौ प्रथमार्धे एवं भवति, जघनचपला इत्यनेन द्वितीयार्धे एवं भवति, तत्र अवान्तरभेदः पुनः एतैः कल्पितः वर्तते। एतदनन्तरम् अर्धसमा गीतिः इति वदन्ति, तथा च वस्तुतः पथ्या इति विपुला इति चपला इति आगतं, तदनन्तरम् अर्धसमा गीतिः इति एकं सूत्रम्, आद्यर्धसमा गीतिः इति। तथा च सामान्यतः आर्यायाः एवं लक्षणमुच्यते, यस्याः पादे प्रथमे द्वादशमात्राः तथा तृतीयेऽपि इति सामान्यतः लक्षणम्। एतच्च लक्षणं वस्तुतः कालिदासकृते ग्रन्थे वर्तते, किं नाम तस्य? श्रुतबोध श्रुतबोधे एव एतद् वर्तते, तत्र षष्ठ श्लोके षष्ठं गुरुज्ञेयम् इति पद्यं, यस्याः पादे प्रथमे इति, उभयं तत्रैव वर्तते लक्षणं। तत्र अर्धसमा गीतिः इति एतेषाम् उल्लेखः तत्र न कृतः, केवलम् एकस्यैव तत्र लक्षणम् उक्त्वा अग्रे गतवन्तः। अत्र तु विशदतया एतत् छन्दशास्त्रे प्रवृत्तमस्ति। आद्यर्धसमा गीतिः इत्यनेन तत्र द्वितीयार्धः यः वर्तते सहोपि सः आद्यसमः एव भवति, द्वितीयार्धस्य आद्यसमत्वे। इत्युक्तौ किम् आगतम्? उभयत्र मात्रा त्रिंशत् इत्यागतं, स्वरा अर्धञ्च इत्युक्तं खलु, तत्र स्वरार्धम् इत्यनेन त्रिंशन्मात्राः भवन्ति पूर्वार्थे, उत्तरमात्रे च उत्तरार्धेपि यदि त्रिंशन्मात्राः एव भवेयुः तर्हि तत्र गीतिः नाम तस्य व्यवहारः, गीतिः इत्युच्यते। तत्र वस्तुतः गीतिः इति एकं, तदनन्तरम् उपगीतिः इति भवति, तदनन्तरम् उद्गीतिः इति भवति, तदनन्तरम् आर्यागीतिः इति भवति। गीतेः तत्र गीतिः इत्यस्य त्रिंशत् त्रिंशत्, तत्र उपगीतिः इत्युक्तौ
तत्र सप्तविंशतिः सप्तविंशतिः इति भवति। उद्गीतिः इत्युच्यते चेत् पूर्वार्धे सप्तविंशतिः उत्तरार्धे त्रिंशन्मात्राः इति। आर्यागीतिः इत्युच्यते चेत् अत्र एवं लक्षणमस्ति, अर्धे वसुगणः आर्यागीतिः, वसुगणे आर्यागीतिः। अत्र प्रथमार्धे अपि स्वरार्धञ्च इति नास्ति, तत्र अष्टौ गणाः वसुशब्देन अत्र अष्टसङ्ख्या ग्राह्या। तत्र यदि प्रथमार्धे अष्टगणाः द्वितीयार्धे च अष्टगणाः भवन्ति तर्हि अस्य आर्यागीतिः इति नाम्ना व्यवहारः। तथा च कति ओहो ओ दृश्यते वा साधु अन्यदेकम् गीतिः इत्यस्य एकम् उदाहरणमत्र दर्शयामि, अत्र पश्यतु, तत्र एतत् शिवानन्दः सा र स न ते न य ने सारसना ते न यने ता वे व क रौ स ये व कृ त कृत्यः त्रिंशत् या ये यौ यो भर्गम् वदति क्षेते स दार च तस्मरति तथा च त्रिंशत् त्रिंशत् भवति। अत्र च वस्तुतः पथ्यायाः अवान्तरभेदः अयं पथ्याय, अत्र गणत्रये अत्र विरामः भवति, सारसना तेनयने इति या ये यौ यो भर्गम् इत्यत्र पदविच्छेदः भवति इति कृत्वा पथ्यागीतिः इति एतद् वक्तुं शक्यते। तत्र च वस्तुतः एवं रूपेण अस्माभिः कियान् समयः जातः? 340। तर्हि इतोपि एकं विषयं प्रतिपादयामि। अत्र पश्यतु, पथ्या इति एका रीतिः भवति, अनन्तरं विपुलायां त्रैविध्यं मया उक्तं, तथा च पथ्या एका, विपुला अन्या, पथ्यायाः विपुलायाश्च कोऽपि सम्बन्धः न भवितुमर्हति। या पथ्या सा पथ्या, विपुला या सा विपुला एव। अत्र पश्यतु, गीतिः पथ्यागीतिः भवितुमर्हति, विपुलागीतिः भवितुमर्हति, चपलागीतिः भवितुमर्हति। तत्र चपला इति या अपरा वर्तते सा कतिविधा भवति इति चिन्तायां क्रियमाणायां चपलापि वस्तुतः पथ्याचपला भवितुमर्हति, विपुलाचपला भवितुमर्हति एवं रूपेण तत्र अस्माभिः योजयितुं शक्यते, बहवः भेदाः अस्माभिः कल्पयितुं शक्यन्ते। वस्तुतः एवं रीत्या चिन्त्यते चेत् अशीतिभेदाः भवन्ति केवलम् आर्यायां, पथ्या विपुला चपला अनन्तरं गीतिः उद्गीतिः उपगीतिः आर्यागीतिः इत्येवं रूपेण एतेष्वेव तत्र एवमेवम् अस्माभिः भिन्नभिन्नया रीत्या योज्यते चेत् तत्र अस्माभिः अशीतिभेदाः अस्माभिः द्रष्टुं शक्यन्ते इति कश्चन विषयः। अपरश्च विषयः अत्र मया एवं प्रदर्श्यते, अत्र पश्यतु क्वचित् एवं प्रश्नः कृतः वर्तते, कति भेदाः भवितुमर्हन्ति आर्यायाम् इति। तत्र एवम् अस्माभिः चिन्तयितुं शक्यते, अत्र पश्यतु, प्रथमः यः गणः, तत्र एकं सूत्रमासीत्, कीदृशं सूत्रम्? अयुङ् नज् इति वर्तते खलु, प्रत्येकः अपि गणः
वस्तुतः पञ्चदा भवितुम् अर्हति सामान्यतः, परन्तु अनेन नियमेन चतुर्धा एव भेदः भवितुम् अर्हति इति आगतम्। तत्र अयुक् यत् भवति तत् चतुर्धा एव भवितुम् अर्हति, यतः ज् न भवितुम् अर्हति, जगणो न भवितुम् अर्हति। तथा च प्रथमस्य गणस्य चत्वारः भेदाः, द्वितीयस्य पञ्च, तृतीयस्य चत्वारः, चतुर्थस्य पञ्च, पञ्चमस्य पुनः चत्वारः एव भेदाः। षष्ठे आगच्छतु, तत्र सूत्रद्वयमेवमस्ति, षष्ठो ज् इति वर्तते नियमः, लौ वा इति अन्यत् सूत्रम्। तथा च षष्ठस्य तु प्रकारद्वयमेव भवितुमर्हति, तदपेक्षया अधिकः प्रकारः न भवति। अनन्तरं सप्तमः कीदृशः इत्युक्तौ, तत्रापि अयं नियमः वर्तते। कीदृशः नियमः? अयुं नजि इति नियमः तत्र प्रवर्तते, तथा च तस्य चत्वारः एव भेदाः। अन्तिमः यः वर्तते सः केवलम् अर्धम् इत्युक्तम्, अर्धोगणः इत्यनेन तत्र एकः एव प्रकारः भवति, यतोहि सामान्यतः अन्ततो गत्वा यद्भवति तद्गुरुरेव भवति। ति इति उच्यते चेदपि गुरुः इत्येव भवति इति कृत्वा तत्र एकः एव प्रकारः। द्वितीयार्धे यदि पश्यामः तर्हि एवं रूपेण अत्र भेदः भवति। द्वितीयेपि पुनः अयन्नियमः वर्तते, अयुङ्नज् इति नियमः परिपाल्यते, परन्तु अत्र कश्चन भेदः भवति। कीदृशः भेदः इत्युक्तौ, तत्र षष्ठः तत्र लघुः वा भवति, अथवा षष्ठः यदि गुरुः स्यात् तर्हि सप्तमः लघुः भवति इति अनयोः कश्चन भेदः। तर्हि तथा च एवम् अस्माभिः भेदाः यदि गण्यन्ते तर्हि काचन बृहत्सङ्ख्या आयाति आर्यायां, प्रायः अष्टलक्षोपरि आयाति, अष्टलक्षोपरि एवं भेदः केवलं आर्यायाम् एवं भेदः भवितुमर्हन्ति। आर्यायाम् इत्युक्तौ वस्तुतः या आर्या एवं रूपेण गणिता, तथा च प्रथमे अर्धे त्रिंशन्मात्राः, द्वितीये च अर्धे सप्तविंशतिमात्राः यत्र भवन्ति तत्र एतादृशाः भेदाः। परन्तु अन्यत्र अस्माभिः चिन्त्यते चेत् इतोपि तत्र भिन्नभिन्नया रीत्या चपलायाम् अन्यथा भवति। एतत्तु वस्तुतः पथ्याया आर्या, अथवा पथ्या इति नियमः मास्तु, तत्र चपला भिन्न आर्यायाम् ओके पथ्या विपुला च भवितुमर्हति। हा प्रश्नः, प्रायः सार्वत्रिकः एवमेव तत्र अस्माभिः लोके गृह्यते, परन्तु अत एव यत्र विशिष्यरचना भवति, यथा वा तत्र सर्वत्र लघुः इति, अथवा तत्र ग्लितिसमानी इति वर्तते, गुरुः लघुः गुरुः लघुः गुरुः लघुः इत्येवं रूपेण यदा रचना क्रियते। एवमेव प्रमाणिका इत्यादि केचन प्रमाणिका पदद्वयं वदन्ति पञ्चचामरं, तत्र तावत् वस्तुतः लघुः गुरुः इत्येवं रूपेण भवति, परन्तु तत्र प्रकारान्तरेणापि तत्र यदा कश्चन नियमः एतैः आचार्यैः कल्पितः वर्तते तत्र लघुः इत्येव अस्माभिः ग्राह्यं भवति। अथ च वस्तुतः कति भेदाः इति अस्माभिः यदा तत् एकदेकेन सूत्रेण द्विर्द्युनन्तदन्तानां सूत्रमासीत् खलु, तत्र द्विर्द्युनन्तदन्तानाम् इत्यत्र यदि अस्माभिः अन्ततो विद्यमानः लघुः इत्येव गुरुः इत्येव गृह्येत तर्हि भेदेषु तदर्थमेव भवितुमर्हति। अतः तथा अस्माभिः, परन्तु सामान्यतः कुतः एवं गन्ते इति सूत्रं प्रविष्टम् इत्युक्तौ, मया एवं चिन्त्यते तत्र उच्चारणं पुरस्कृत्यैव अस्माभिः व्यवस्था कल्प्यते। यदा अस्माभिः विरामः दीयते, लघुर्वा भवतु गुरुर्वा भवतु, पदान्ते विरामः यदा दीयते तदानीं कश्चन लघुः अपि गुरुभूतः एव भवति इति कृत्वा तत्र एतत् पद्यमपि तथैव भवति इति मन्ये। सदार्चत स्मरति इत्येव खलु अस्माभिः उच्यते।
यद्यपि ति इति लघुभूतः अयम् अक्षरः तथापि एवमेव भवति इति कृत्वा तत्र एवं नियमः गन्ते इति स्थापितः वर्तते। अतः गणनावसरे आर्यायां एवमेव गणना कार्या इति तत्र एतैः आचार्यैः प्रक्रिया कल्पिता वर्तते। अपि च तत्र एतत् मया यद्यत् चिन्तितं तत्सर्वं तत्र मात्रा विषये अपि च आर्या विषये एतदपेक्षया आर्याम् अतिरिच्य तत्र केवलं मात्रा छन्दः इत्यपि तत्र बहवः छन्दोभेदाः तत्र वर्णिताः दृश्यन्ते। अत एव एतेषां सम्भूय एकं नाम गणच्छन्दः इति दीयते। पथ्या विपुला चपला गीतिः उद्गीतिः उपगीतिः आर्यागीतिः इति एतेषां नाम गणच्छन्दः इति। एतदतिरिक्तं यद्भवति तत्र मात्राच्छन्दः इति नाम्ना व्यवहारः भवति, केवलं मात्राच्छन्दः इति व्यवहारः। अत एव गणच्छन्दः तत्र मात्रामात्रं गण्यते। यथा अस्माभिः वैदिकेषु ग्रन्थेषु केवलम् अक्षरसङ्ख्यामात्रम् अस्माभिः गृह्यते, तत्र नियमः कोऽपि अस्माभिः न दृश्यते। तद्वदेव यत्र केवलं मात्रामात्रम् अस्माभिः गण्यते तेषां मात्राच्छन्द इति व्यवहारः, यत्र गणपूर्वकं मात्राशाः गणना क्रियते तत्र गणच्छन्दः इति व्यवहारः इति सामान्यतः भेदः। तत्र वृत्तच्छन्दः अक्षरच्छन्दः इति तावत् अन्यदेव, तत्र ये भेदाः भवन्ति तत्र तत् अन्यत् प्रकारान्तरेण यतिः आचार्यैश्चिन्त्यते। तत्र वृत्तच्छन्दसि अपि तत्र अर्धसमवृत्तं समवृत्तं विषमवृत्तम् इति भवति। तत्र एते तत्र द्वितीयं पद्यं किमस्ति मुण्डकमाण्डुक्यस्य प्रज्ञानांशुप्रतानैस्थिरचरणिकरव्यापिभिर्व्याप्यलोकान् भुक्त्वा भोगान् स्थविष्ठान् पुनरभिधिषणोद्भासितान् कामजन्यान् पीत्वा सर्वान् विशेषान् स्वपिति मधुरभुक् मायया भोजयन्नः माया सङ्ख्यातुरीयं परमृतमजं ब्रह्म यत्तन्नतोऽस्मि। अगर्त उन्नर्के अगर्तन यत् तत्र अन्तिमे पादे तत्र एतत् वस्तुतः शार्दूलविक्रीडिते इदं सम्यक् वर्तते। तदुत्तरपद्यं यदस्ति तत् पीत्वा सर्वान् लोकान् स्वपिति मधुरभुग्माय पात्वसो नस्तुरीयः यो विश्वात्मा विधिज विषयान् प्राश्य भोगान् स्थविष्ठान् पश्चाच्चान्यान् स्वमतिविभवान् पश्चाच्चान्यान् स्वमतिविभवान् सर्वान् मायासङ्ख्यातुरीयं परममृतमजं ब्रह्म यत्तन्नतोऽस्मि तथा च एकविंशत्यक्षरघटितं भवति स्रग्धरा जाता। अत्र वस्तुतः तत्र उपजातिः इति अस्यापि नाम वर्तते। उपजातिः इति सामान्यतः अत एव मया उक्तं तत्र वस्तुतः एतत् विषमच्छन्दसि अन्तर्भवति इति वक्तुं शक्यते, परन्तु सर्वत्र विषमत्वं नास्ति, पादत्रये एकया रीत्या अन्तिमे च द्वेधा। तत्र सामान्यतः उपजातिः इति इन्द्रवज्रायाः उपेन्द्रवज्रायाश्च यत्र मेलनं भवति तत्र उपजातिः इत्युच्यते, परन्तु अस्यापि उपजातिनाम्ना व्यवहारः कृतः वर्तते अस्मिन् शास्त्रे। शास्त्रे अत्रैव वर्तते उपजातिः इति। तत्र वस्तुतः अग्रे पञ्चमे वा षष्ठे वा अध्याये तत्र एते सर्वे विषयाः अत्र विचारिताः सन्ति। तत्र इदं पद्यमपि अत्र अस्माभिः उपजातिनाम्ना व्यवहारः कर्तव्यः इति। बहुत्र उपजातिः भवितुमर्हति,
अयमपि उपजातिवृत्ते इति तत्र एवमस्ति तथा च कुतः एतदुक्तम् इत्युक्तौ तत्र अक्षरच्छन्दसि समच्छन्दः विषमच्छन्दः अर्धसमच्छन्दः इति तत्र मालभारिणी इत्यादिकं यद्वर्तते प्रथमे पादे एकाक्षर एकादश द्वितीये च द्वादश भवति प्रथमे दश द्वितीये एकादश इत्येवं रूपेण तत्र अयुक्पादेषु एका रीतिः युक्पादेषु च एका रीतिः इत्येवं रूपेण तत्रापि भेदाः एतैः आचार्यैः चिन्तिताः वर्तन्ते वस्तुतः एतत् किमर्थम् उत्साहजनकमासीत् इत्युक्तौ एतच्च वस्तुतः तैः आचार्यैः तदा रचितं प्रायः सार्धद्विसहस्रवत्सरेभ्यः प्राक् तदानीमपि एतादृशभेदाः विचारिताः इत्युक्तौ तादृशं साहित्यम् आसीदिति अहं भावये नो चेत् एवं विचारणां कर्तुम् अवसरः एव नास्ति परन्तु ते ग्रन्थाः इदानीं तावन्तः नोपलभ्यन्ते एव तत्र आर्यायाम् अवान्तरभेदाः एतावद्रूपेण एतैः चिन्तिताः इत्युक्तौ तथा नास्ति यतोहि तत्र सोदाहरणम् अपि सम्भावनामात्रेण किञ्चिदेव अस्माभिः सामान्यतः चिन्तयितुं शक्यते परन्तु तेषां नामपूर्वकं निर्देशः वर्तते सम्भावनामात्रेण केवलं का गणना भवितुमर्हति का संख्या भवितुमर्हति इति सूत्रं रचयितुं शक्यते परन्तु तेषां नामोल्लेखपूर्वकम् एवं भवति चेत् अस्याः एवन्नाम एवं भवति चेत् अस्याः एवन्नाम इति नामोल्लेखपूर्वकं करणेन यावता सः रागः न प्रसिद्धः तावता नाम तु नायाति सङ्गीतेपि अतः बहु आसीद् इति अहं चिन्तयामि भवतु तत्र विशिष्टाः पण्डिताः आसन् तेषां पुरतः किञ्चित् वक्तुम् अवकाशो लब्ध इति अनेके धन्यवादाः नमांसि छन्दशास्त्रस्य एतादृशं विशिष्टं स्वरूपं निहितमस्ति इति अस्माभिः इदानीं ज्ञायते बहुविधाः प्रभेदाः सन्ति इति आवेदितम् इदानीं तेभ्यः धन्यवादाः समर्प्यन्ते किन्तु अत्र एका आशंका भवति एतादृशछन्दशास्त्रं विनापि श्लोकाः अस्माभिः रच्यन्ते अथवा रचनार्थं प्रयत्नः क्रियते इति तु अस्ति तर्हि अस्य छन्दशास्त्रस्य किं प्रयोजनम् इति आशंकायां यथा अपूर्वसाधनीभूत पर्णतोद्देशेन जुहूद्देशेन पर्णताविधिः तद्वदेव इदं छन्दशास्त्रम् अधीत्य श्लोकानां रचने सति अभ्युदयं कल्पयामः किन्तु यदि अस्य छन्दशास्त्रस्य एतादृशं वैपुल्यमस्ति एकस्मिन्नेव छन्दसि एतादृशं लक्षश स्वरूपमस्ति अस्य तर्हि कदा इदं सर्वं पठित्वा श्लोकान् रचयामः इति न विद्मः न विजानीमः अतः एवमेव यथा ज्ञायते तथा किञ्चित् पद्यं रचयित्वा विरमामः इत्येव प्रतीयते इदं श्रुत्वा तथापि एतादृशं स्वरूपम् आवेदितवद्भ्यः धन्यवादान् वितरामि व्याकरणशास्त्रमधीत्य न कोऽपि वाक्यरचनां करोति सङ्गीतशास्त्रमधीत्य न कोऽपि गानमेकं रचयति परन्तु विद्यमानस्य परिशीलनं एतैः आचार्यैः क्रियते कालान्तरे अनेन उपयोगः महान् स्याद् इति कृत्वा अतः एतादृशं स्वरूपम् आवेदितवद्भ्यः धन्यवादान् वितनोमि एवम् अत्र समवेताः सर्वेपि आचार्याः तेषां सर्वेषामपि एवं सुहृद्भ्यः अन्येपि बहवः ततः समागताः सन्ति तेभ्यः सर्वेभ्योऽपि धन्यवादान् वितीर्य विरमामः शान्तिपाठेन सभायं समाप्यते ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति